स्वान् विश्वदस्वमयक्ष्मया नमस्ते अस्त्वायुधाय नाददाय धृष्णवे उभाभ्यामदते नमो बाहुभ्यां तव धन्वने हेतिरस्मान् ऋणक्त्व विश्वदहाथो यैषधिस्तवारे अस्मन्निधे हितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रशाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो जगतां पतये नमो नमो रुद्राय ददाविने क्षेत्रा भ्य विविध्यन्तेभ्यश्च वो नमो नमवगणाभ्यस्तृगोहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो वो नमो शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथगारेभ्यश्च वो नमो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो निषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयेभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः ये च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिजकण्ठाय च नमः कपर्धिने च व्यप्तकेशाय च नमः सहस्राक्षाय च नमो गिरिशाय च शिवविष्टाय च नमो मेढष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षि वृद्धाय च संवृद्धने च नमो सूर्याय च नमः पर्ण्याय च वर्णशुद्ध्याय च नमोपगुरमाणाय चाभिघ्नते आख्यदते च प्रख्यदते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वद्येभ्यो नमः हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्विषीमते पटीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेतिये जगदां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः सूराय अन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय पतये नमो नमो निषज्ञनैषधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषेरवे परिसराय अरण्यानां पतये नमो नमः सृगादिभ्यो अधिकागुंसभ्यो मुष्णतां पतये नमो नमो सिंहभ्यो नक्तञ्चदभ्यः प्रकृन्दानां पतये नमो नमो मुष्णीशिने गिरिशराय गुरुञ्जानां पतये नमो नमैषमभ्यो धन्वादिभ्यश्च वो नमो नमः धन्वानेभ्यः प्रजिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो वो नमो नमो सिद्भ्यो विद्येभ्यः नमः ऊर्म्याय तावस्वन्याय नमः स्रोतस्याय तद्दीप्याय च नमो ज्येष्ठाय जगनिष्ठाय नमः पूर्वजाय लाभरजाय नमो मध्यमाय लाभगल्भाय नमो जघन्याय च बुद्ध्याय नमः सोभ्याय च प्रतिसर्याय नमो याम्याय क्षेम्याय नमः वर्वर्याय खल्याय नमः श्लोक्याय वसान्याय नमो वन्याय कक्ष्याय नमः श्रवाय प्रतिश्रवाय नमः आशसेनाय शरधाय नमः शूराय नमो वर्मिणे च परूधने च नमो बिल्मिने च कवचने च नमः श्रुताय श्रुतसेनाय च नमो कृष्णवे च प्रमृषाय नमो दूताय च प्रहिताय नमो निषङ्गिने च सुधमते च नमस्तेष्णे च वेतायुधने नमः श्रुत्याय पत्याय नमः काट्याय नीप्याय नमः सूर्याय सरस्याय नमो नाद्याय वैशन्ताय नमः कूप्याय च पट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय तप्याय नमो वात्याय च रेश्म्याय नमो वास्तव्याय च वास्तुपाय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय
वधाय च नमो हन्त्रे च हनैयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च दीर्घ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमातार्याय लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाक्याय च क्षयनाय च नमः कबर्धिने च पुलस्तये च नमो गोष्ट्याय च गृह्याय च नमः स्तल्भ्याय च गेह्यायोश्चमलराय च पिताततस्यामतवरुद्रप्रणीतौ मानो महान्तपतमकं मानवक्षं तपतमानवक्षितं मानवधीप्यतरं मोदमातरं प्रयामानस्तनवो रुद्ररीर्षः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो अन्नसावधे मते आराते गोढमे भाभ्यामुदते नमो बाहुभ्यां तव तन्मने परिते तन्मनो हेतिरस्मान् वृणक्क विश्वतः अथो यैश्रुतिस्तवारे अस्मिन् निदेहितं नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पतीनां पतये नमो नमो बभ्रुषाय जव्यादिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्येत्येजरां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूदाय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो मे द्वात्रिकोशश्च मे षट्त्रिकोशश्च मे चत्वारिकोशश्च मे चतुश्चत्वारिकोशश्च मे अष्टाचत्वारिकोशश्च मे वायश्च प्रसवश्चाल्पिजश्च क्रतुश्च चतुश्च मूर्धा च विश्वेश्चान्द्यायनश्चान्द्यश्च भुवनश्च भुवनश्चाधिपतिश्च मधुपतिष्याम्यमुतपदिश्याम्यमुतमतें देवेभ्यो मुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो न मदन्तु शान्तिः यज्ञेन कल्पता विश्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् मे पञ्चज मे सप्तश मे नवश मे एकादशज मे त्रयोदशज मे पञ्चदशज मे सप्तदशज मे नवदशज मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतुस्र